ब्रह्मपुराणम् त्रयःसप्तत्यधिकशततमोऽध्यायः भीमेश्वरतीर्थवर्णनम् ब्रह्मोवाच ऋषिसत्रम् इति ख्यातम् नारद निषेधोस्तपसे यत्र यत्र शिवः तत्रेदम् वृत्तमाख्यास्ये देवर्षि पित्रो बृंहितम् शृणु यत्नेन वक्ष्यामि सर्वकामप्रदं शुभम् सप्तधा व्यभजन् गङ्गाम् ऋषय सप्त नारद दाक्षिणेयी स्यात् वैश्वामित्री तदुत्तरा पराज्ञेया गौतमी मध्यतशुभा भारद्वाजे स्मृता चान्या आत्रेयी चेत्यथा परा जामदग्नी तथा चान्या सप्तधा तैः सर्वे ऋषिभिस्तत्र यष्टोमिष्टैर्महात्मभिः निष्पादितम् महासत्रम् ऋषिभिः पारधर्षिभिः एतस्मिन्नन्तरे तत्र देवानां प्रबलो रिपुः विश्वरोपयिति ख्यातो मुनीनां सत्रमभ्यगात् ब्रह्मचर्येण तपसात् तानाराध्य यथाविधि विनयेनाथ पप्रषीन् सर्वाननुक्रमात् विश्वरूपच ध्रुवं सर्वे यथा कामं मम स्वास्थ्य ये न हेतुना यतस्य बलवान पुत्रो देवानामपि नामपि दुर्धरः यज्ञेर्वा तपसवापि भुण योक्तो मरहथ ब्रह्मवाच तत्र प्राह महाबुद्धेर विश्वामित्रो महामनाः विश्वामित्रो वाच कर्मणा तात लभ्यन्ते फलानि विविधानि च त्रयाणां कारणानां च कर्म प्रथमकारणम् ततश्च कारणं कर्ता ततश्चान्यत् प्रकीर्तितम् उपादानं तथा बीजं न च कर्मविदुर्बुधाः कर्मणां कारणत्वं च कारणे पुष्कले सति भावाभावो फले दृष्टो तस्मात् कर्माश्रितं फलम् कर्मापि द्विविधं ज्ञेयं क्रियमाणं तथा कृतम् कर्तव्यं क्रियमाणस्य साधनं यद्यदुच्यते तद्भावा कर्मसिद्धौ च उभयत्रापि कारणम् यद्यद्भावयते जन्तोः कर्म कुर्वन् विचक्षणः तद्भावनानुरूपेण फलानि इ रुच्यते तद्भावनानुरूपेण फलनिष्पत्ति रुच्यते करोति कर्म विधिवात् विना भावनाय यदि अन्यथास्य फलम सर्वं तस्य भावानुरूपतः तस्मात् तपो व्रतं दानं जप यज्ञादि का क्रियाः कर्मणस्त्वनुरूपेण कर्म फलं दास्यन्ति भावतः भावानुरूपेण कर्म वै दास्यते फलम् भावस्तु त्रिविधो ज्ञेयः सात्विको तामसस्तु तथा ज्ञेयः फलं कर्मानुसारतः भावनानुगुणं चेति विचित्र कर्मणां स्थितिः तस्मादिच्छानुसारेण भावं कुर्याद्विचः पश्चात्कर्मापि कर्तव्यं फलदातापि तद्विधं फलं ददाति फलिनां फले यदि प्रवर्तते कर्म कारोना तत्रास्ति कुरियत कर्म स्वभावतः तदेवचो पदानादि सत्वादि गुणाभेदतः भावाद् प्रारभते तद्वद् भावे फलमाप्यते भावाद् प्रारभते तद्वद् भावे फलमावप्यते धर्मार्थकाममोक्षाणां कर्म चैव कारणम् धावस्थितम् भवेत्कर्म मुक्तिदम् बन्धकारणम् स्वभावानो गुणम् कर्म स्वस्यैवेह परत्र च फलानि विविधान्यशो करोति समतानुगम् एक पदार्थ सौ भावर्भेद प्रदृश्य क्रियते भुज्यते वापि तस्माद् भावो विशिष्यते यथा भावं कर्म कुर यते व्यसी ब्रमोवाच एतच्छुत्वा ऋषैर्वाक्यं विश्वामित्रस्य धीमतः तपस्तप्त्वा बहु कालं तामसं भावमाश्रितः विश्वरोपकर्मभीमं चकारसुरभीषणं पश्यत्सु ऋषिमुख्येषु नित्यशः आत्मकोपानुसारेण भीमं कर्म तथा करोत् भीषणे कुण्डखाते तु भीषणे जात वेदसी भीषणं रौद्रपुरुषम् ज्ञात्वात्मानं गुहाशयम् एवं तपन्तमालक्ष्य भगुवच्च शरीरिणी जटाजूटं विनात्मानं न च वृत्रो व्यजीयत वृथात्मानं विश्वरूप जो य जातवेदसी स वरुणः स च स्यात् सर्वमेव च त्यक्त्वात्मानं जटामात्रं हुतवान् वृजि नोद्भवः वृत्रइ प्रत्युच्यते वेदे सच्चापि वृजिनो भवत् भीमस्य महिमानं को जानाति जगदी जगदीदिशो भीमस्य महिमानं को जानाति जगदीशितुः सृजत्य शेषमपि यो न च संघेन लिप्यते ीति संकीर्त्य स वाश्वराः भीमेश्वरं नमस्कृत्य जग्मुस्वम् स्वमथाश्रमम् विश्वरोप मह भीमो भीमकर्मा तथा कृतिः भीमभावो भीमतनुम् ध्यात्वात्मानं जुहावः तस्मात् भीमेश्वरो देवः पुराणे परिफट्यते तत्र स्नानं च दानं च मुक्तिदं मात्र संशयः इति पठति श्रणोति यस्य भक्त्या विभुदपतिं शिवमत्र भीमरूपं जगति विदितमशेष पापहारी स्मृति पदः शरणेन मुक्तिदश्च गोधावरी तावद शेषपाप समोहहन्त्री परमार्थधात्री सदैव सर्वत्र विशेषतस्तु यत्राम्बुराशिम् समनुप्रविष्टा स्नात्वा तु तस्मिन् सुकृति गोदावरि वारिधि सङ्गमेयः उद्धृत्य तीव्रान् निरयाधशेषात् स पूर्वजान्यति पुरम् पुरारेः वेदान्तवेद्यं यदुपासितव्यम् तद्ब्रह्म साक्षात् खलु भीमनाथः दृष्टे हि तस्मिन्न पुनर्विशन्ते संस्मृत्य मुग्र दुःखा इति श्रीब्राह्मे महापुराणे त्रयःसप्तत्यधिकशततमोऽध्यायः